दशमस्कन्धः अथ सप्तचत्वारिंशोऽध्यायः फ्रम् श्लोका 53। श्रीशुक उवाच कृतसन्देशैर्व्यपेन्द्रभज्वराः उद्धवं पूजया चक्रुर्ज्ञात्वात्मानमधोक्षजम् उवाच कतिचिन्मासान् गोपीना विनुदन् शुचः लीला कथां गायन् रमयामास गोकुलम् यावन्त्यहानिनन्दस्य व्रजे वासीत उद्धवः शौकसां क्षणः प्राणान् यासन् कृष्टस्य वार्तया गिरिद्रोणीर्वीक्षन् कुसुमितान् द्रुमान् संस्मारयन् रेमे हरिदासो व्रजौकसाम् गोपीनां कृष्णावेशात्मविक्लवम् उद्धवः परमप्रीतः तानमस्यन् इदं जगौ परं तनुभृतो भुवि गोपवध्वो गोविन्द एव निखिलात्मनिरूढ भावाः यद्भवभियो मुनयो वयं च
वाञ्छन्ति यद्भवभियो मुनयो वयं च ब्रह्मजन्मभिरनन्तकथारसस्य ब्रह्मजन्मभिरनन्तकथारसस्य किं ब्रह्मजन्मभिरनन्तकथारसस्य एताः परं तनुभृतो कविकोपबद्धो गोविन्द एव निखिलात्मनिरूढभावाः वाञ्छन्ति यद्भवभियो मुनयो वयं च किं ब्रह्मजन्मभिरनन्तकथारसस्य देवास्त्रियो वनचरी व्यभिचारदिष्टाः वेमास्त्रियो वनचरी व्यभिचारदुष्टाः वेमास्त्रियो वनचरी व्यभिचारदुष्टाः कृष्णे क्वचैष परमात्मनिरूढभावः कृष्णे क्वचैष परमात्मनिरूढभावः कृष्णे क्वचैष परमात्मनिरूढभावः ईश्वरो अनुभजतो विदुषोऽपि साक्षात् अन्वेषणानुभजतोऽपि साक्षात् अन्वेषणानुभजतोऽपि साक्षात् यस्तनोत्यगदराज इवोपयुक्तः श्रेयस्तनोत्यगदराज इवोपयुक्तः श्रेयस्तनोत्यगदराज इवोपयुक्तः वेमास्त्रियो वनचरीभिनादुष्टाः कृष्णे क्वचैष परमात्मनिरूढभावः नन्वेश्वरो अनुभजतोऽपि दिशोऽपि साक्षात् श्रेयस्तनोत्यगदराज इवोपयुक्तः वयं श्रियोऽङ्ग उनितान्तरते प्रसादः नायं श्रियोऽङ्गमुनिनान्तरते प्रसादः नायं श्रियोऽङ्गमुनिनान्तरते प्रसादः योषिता नलिनगन्धरुचां कुतोऽन्याः सर्योषितां नलिनगन्धरुचां कुतोऽन्याः सर्योषितां नलिनगन्धरुचां कुतोऽन्याः वासोत्सवेस्य भुजदण्डगृहीतकण्डलब्धासि शाम्य उदगात् व्रजवल्लवीना रासोत्सवेस्य भुजदण्डगृहीतकण्डलब्धाशिशाम्य उदगात् व्रजवल्लवीनाम् रासोत्सवेस्य भुजदण्डगृहीतकण्डलब्धाशिशाम्य उदगात् व्रजवल्लवीनाम् नायं श्रियोऽङ्गमुनितान्तरते प्रसादः सर्योषितां नलिनगन्धरुचां कुतोऽन्याः रासोत्सवेस्य भुजदण्डगृहीतकण्ठलब्धाशिशाम्य उदगात् व्रजवल्लवीनाम् महो चरणरेणुजुषामहं स्याम् आसामहोचरणरेणुजुषामहं स्याम् आसामहोचरणरेणुजुषामहं स्याम् वृन्दावने किमपि गुल्मलतौषधीनाम् वृन्दावने किमपि गुल्मलतौषधीनाम् वृन्दावने किमपि गुल्मलतौषधीनाम् त्यजन् स्वजनम् आर्यपथं शहित्वा यागस्त्यजं स्वजनमार्यपथं च हित्वा यागस्त्यजं स्वजनमार्यपथं च हित्वा तेजुः मुकुन्द पदवीं श्रुतुभिर्विमृग्याम् तेजो मुकुन्दपदवीं श्रुतिभिर्विमृग्याम् तेजो मुकुन्दपदवीं श्रुतिभिर्विमृग्याम् आसावहोचरणरेणुजुषामहं स्याम् वृन्दावने किमपि गुल्मलतौषधीनाम् यागस्त्यजं स्वजनमार्यपथं च हित्वा तेजो मुकुन्दपदवीं श्रुतिभिर्विमृग्याम् या वै श्रियार्चितमजादिभिराप्तकामैः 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 योगेश्वरेरपि यदात्मनिरासगोष्ठ्याम् योगेश्वरेरपि यदात्मनिरासगोष्ठ्याम् योगेश्वरेरपि यदात्मनिरासगोष्ठ्याम् कृष्णस्य तद्भगवतः चरणारविन्दम् कृष्णस्य तद्भगवतः
स्तनेषु विजहुः परिरभ्यतापम् यस्तं स्तनेषु विजहुः परिरभ्यतापम् यस्तं स्तनेषु विजहुः परिरभ्यतापम् यावेष्याजितमजातिभिराप्तकामैः योगेश्वरे अभिरात्मनिरासभोष्णा कृष्णस्य तद्भगवतः शरणारविन्दम् यस्तं स्तनेषु विजहुः परिरभ्यतापम् वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् उवाच श्रीशुक उवाच श्रीशुक उवाच गोपीरनुज्ञाप्य यशोदानन्दमेव च गोपीरनुज्ञाप्य यशोदानन्दमेव च गोपीरनुज्ञाप्य यशोदानन्दमेव च गोपानामन्त्यदाशार्हो यास्यनारुरुहे रथम् गतं समासाद्य नाम उपायनपानयः वृन्दादयोनुरागेण प्रावोचन् अस्तु लोचनाः वृत्तयो न स्युः कृष्णपादाम्बुजाश्रयाः वाचोऽपि दायिनीर्नाम्नां कायः तत्प्रह्वणादिशो भ्राम्यमानानां यत्र क्वापीश्वरेच्छया चरितैर्गाने रतिर्न कृष्ण ईश्वरे भाजितो गोपैः कृष्णभक्त्या नराधिप उद्धवः पुनरागच्छन् मथुरां कृष्णपालिताम्
कृष्णाय प्रणिपत्याः भक्त्युत्रेकं व्रजोकसा कृष्णाय प्रणिपत्याः भक्त्युत्रेकं व्रजोकसा कृष्णाय प्रणिपत्याः भक्त्युत्रेकं व्रजोकसा देवाय रामाय राज्ञे च उपायनान्यदा वसुदेवाय रामाय राज्ञे च उपायनान्यदात् वसुदेवाय रामाय राज्ञे च उपायनान्यदात् कृष्णाय प्रणिपत्याः भक्त्युत्रेकं व्रजोकसा वसुदेवाय रामाय राज्ञे च उपायनान्यदात् इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे